अष्टादशाध्याय मोक्षयोग अर्जुन वाच संन्यासस्य महाबाहो त्वत्तमिच्छामि वेदितुं त्यागस्य च ऋषिकेश पृथक् केशिनिषूदन। श्री भगवान उवाच काम्यानां कर्मणां न्यासं संन्यासं कवयो विदु सर्वकर्म फलत्यागं प्राहुस्त्यागं विचक्षणः। त्याज्यं दशवदित्तेके कर्म प्राहुर्मनीषिणः यज्ञदान तपःकर्म न त्याज्यम् इति चापरे। निश्चयं शृणु मे तत्र त्यागे भरत सत्तम त्यागो हि पुरुषो व्याघ्रो त्रिविध संप्रकीर्तितः। यज्ञदान तपःकर्म न त्याज्यं कार्यमेव तत् यज्ञदानं तपश्चैव पावनानि मनीषिणाम्। एतान्नपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानिति मे पार्थ निश्चितं मतमुत्तमम्। नियतस्य तु सन्न्यासो कर्मणो नोपपद्यते मोहात् तस्य परित्याग तामस परिकीर्तितः। दुःखमित्येव यत्कर्म कायक्लेशो भयात् त्यजेत् स कृत्वा राजसं त्यागं नैव त्यागो फलं लभेत्। कार्यम् इत्येव यत्कर्म नियतं क्रियते अर्जुन सङ्गं त्यक्त्वा फलं चैव स त्यागो सात्विको स्मृतो। न दृष्ट्या कुशलं कर्म कुशलेनानुषज्यते त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशयो। न हि देहभृता शक्यं त्यक्तुं कर्मन्न शेषतः यस्तु कर्म फलत्यागी स त्यागीत्यभिधीयते। अनिष्टमिष्टं मिश्रं च त्रिविधो कर्मणो फलं भवति यत्यागिनां तत्तो न तु सन्न्यासिनां क्वचित्। पंचमानि महाबाहो कारणानि निबोध मे सांख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम्। अधिष्ठानं तथा कर्ता करणं च पृथग्विधम् विविधाश्च पृथक् चेष्टा दैवं चैवात्र पंचमम्। शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः न्याय्यं वा विपरीतं वा पञ्चैते तस्य हेतवः। तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः पश्यति अकृतो बुद्धित्वान् न स पश्यति दुर्मति। यस्य नाहङ्कृतो भावो बुद्धि यस्य न लिप्यते हत्वापि स इमां लोकान् न हन्ति न निबध्यते। ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना करणं कर्म कर्तेति त्रिविधो कर्म संग्रह। ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः रच्यते गुणसङ्ख्यानि यथावच्छृणुतान्यपि। सर्वभूतेषु येनैकं भावमव्ययमीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकम्। पृथक्त्वेन तु यज्ज्ञानं नानाभावान् पृथक् विधान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसम्। यत्तु कृष्णवदेकस्मिन् कार्ये सक्तम् अहेतुकम् अतत्तार्थपदल्पं च तत्तामसम् उदाहृतम्। नियतं सङ्गरहितम् अरागद्वेषतः कृतम् अफलप्रेक्षुना कर्म यत्तत् सात्विकमुच्यते। यत्तु कामेक्षुना कर्म साहंकारेण वा पुनः
क्रियते बहुलायासं तत्राजसम् उदारितम्। अनुबन्धं क्षयं हिंसाम् अनपेक्ष च पौरुषं मोहादारभते कर्म तामसमुच्यते। मुक्तसंग अनहंगवादी धृत्युत्साह समन्वित सिद्धो सिद्ध निर्विकार कर्ता सात्विक उच्यते। अजितो प्रकृतो स्तब्धो शठो निष्कृतिको अलस विषादी दीर्घसूत्री च कर्ता तामस उच्यते। बुद्धिर्भेदं धृतेश्चैव भूनतस्त्रिविधं शृणु प्रच्यमानम् अशेषेण पृथक् तेन धनञ्जय। प्रवृत्तिं च निवृत्तिं च कार्याकर्ये भयाभये बन्धं मोक्षं च या वेत्ति बुद्धि सा पार्थ स्वात्तिकी। यया धर्मम् अधर्मं च कार्यं चाकर्यमेव च अयथावत् प्रजानाति बुद्धि सा पार्थ राजसी। अधर्मं धर्ममिति या मन्यते तमसा वृथा सर्वार्थान् विपरीतांश्च बुद्धि सा पार्थ तामसी। धृत्या यया धारयते मन प्राणेन्द्रिय क्रिया योगेन अव्यभिचारिण्या धीत्री सा पार्थ स्वात्तिकी। यया तु धर्म कामार्थान् धृत्या धारयते अर्जुन प्रसंगेन फलाकांक्षी धृति सा पार्थ राजसी। यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति दुर्मेधा धृति सा पार्थ तामसी। सुखं तिदानीं त्रिविधं शृणु मे भरतर्षभ अभ्यासाद् रमते यत्र दुःखान्तर्च निगच्छति। यत्तदग्रे विषमिव परिणामे अमृतोपमम् तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धि प्रसादजम्। विषयेन्द्रिय संयोगात् यत्तदग्रे अमृतोपमम् परिणामे विषमिव तत्सुखं राजसंस्मृतम्। यदग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रालस्य प्रमादत्वं तत्तामसम् उदारतम्। न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्त्वं प्रकृतिजैर्मुक्तं यदेभिः सत्त्रिभिर्गुणैः ब्राह्मणो क्षत्रियो वैश्यान् शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभावो प्रभवैर्गुणैः शमो दमस्तपो शौचं क्षान्तिरार्जवमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्म कर्म स्वभावजम्। शौर्यं तेजो धृतिर्दाक्षं युद्धे च पलायनं दानम् ईश्वरभावश्च क्षात्रं कर्म स्वभावजम्। कृषि गौरक्ष वाणिज्यं वैश्यकर्म स्वभावजम्। परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजम्। स्वे स्वे कर्मण्यभिरत संसिद्धिं लभते नरा स्वकर्म निरता सिद्धिं तथा यथा विन्दति तस्मिन्। यतो प्रवृत्तिर्भूतानां येन सर्वमिदं ततं स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः। श्रेयान् सधर्म विगुणो परधर्मास्वनुष्ठितात् स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषम्। सहजं कर्म कौन्तेय सदोषमपि न त्यजेत्
सर्वारंभा हि दोषेण धूमेनाग्निरिवावृताः। असक्त बुद्धि सर्वत्र जितात्मा विगत स्पृह निष्कर्म सिद्धिं परमां संन्यासेनाधिगच्छति। सिद्धिं प्राप्तो यथा ब्रह्मो तथाप्नोति निबोध मे। समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा। बुद्ध्या विशुद्धया युक्तो धृत्तात्मानं नियम्य च शब्दादीन् विषयं त्यक्त्वा रागद्वेषौ बुधस्य च विविक्तसेवी लग्घासि यतो वाक्कय मानस। ध्यान योग परो नित्यं वैराग्यं समुपाश्रितः। अहंकारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्मामो शान्तो ब्रह्म भूयाय कल्पते। ब्रह्मभूत प्रसन्नात्मा न शोचति न कांक्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते पराम्। वक्त्या माम् अभिजानाति यावाञ्जस्यास्मि तत्ततः। ततो मां तत्ततो ज्ञात्वा विशते तद् अनन्तरम्। सर्वकर्मण्यपि सदा कुर्वाणो मद्वपाश्रय मत्प्रसादात् अवाप्नोति शाश्वतं पदमव्ययम्। चितसा सर्वकर्माणि मयि संगनस्य मत्परा। बुद्धियोगम् उपाश्रित्य मच्चित्त सततं भव। मच्चित्त सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि। अथ चेत्त्वम् अहङ्कारान् न शुष्यसि विनङ्क्षसि। यदहङ्कारमाश्रित्य न जप्स्य इति मन्यसे मिथ्यैष व्यवसायस्ते प्रकृतिस्त्वां नियोक्ष्यति। स्वभावजेन कौन्तेय निबद्धो स्वेन कर्मणा कर्तुं नेच्छसि यन्मोहात् करिष्यस्व वशोऽपि तत्। ईश्वर सर्वभूतानां हृद्यशरीर्जुन तिष्ठति। भ्रामयन् सर्वभूतानि यन्तारूढानि मायया। तमेव शरणं गच्छ सर्वभावेन भारत। तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम्। इति ते ज्ञानमाख्यातं गुज्जाद्गुज्जतरं मया विमृश्यैतद् अशेषेण यथेच्छसि तथा कुरु। सर्वगुज्जोतमं भूय शृणु मे परमं वचः। इष्टोषि मे दृढम् इति ततो वक्ष्यामि ते हितम्। मन्मना भव मद्भक्तो मदयाजी मां नमस्कुरु। मामे विश्यसि सत्तं ते प्रतिजाने प्रियोऽसि मे। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज। अहं त्वां सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः। इदं ते न तपस्काय न भक्ताय कदाचन। न च अस्तु शवे वाच्यं न च मां युद्ध सूयति। य इदं परमं गुज्जं मद्भक्तिश्च विधास्यति। भक्तिं मयि परां कृत्वा मामे वैश्यत् संशया। न च तस्मान् मनुष्येषु कश्चिन् मे प्रियकृत्तमः। भविता न च मे तस्मात् अन्नो प्रियोतरो भुवि। अदृश्यते च इमं धर्म्यं संवादमावयो। ज्ञानयोग्येन तेनाहम् इष्टस्याम् इति मे मतिः। श्रद्धावान् अनसूयश्च
शृण्वादपि यो नर सोऽपि मुक्तो सुवाङ्लोकान् प्राप्नुयात् पुण्यकर्मणाम् क्वचित् एतत् श्रुतं पार्थ त्वयैकाग्रेण चेतसा क्वचित् अज्ञानसम्मोहो नष्टस्ते धनञ्जय। अर्जुन वाच नष्टमोहो श्रुतिर्लब्धा तत्तु साधनमयाच्युत स्थितोऽस्मि गतसन्देहो करिष्ये वचनं तव। संजय वाच इत्थं वासुदेवस्य पार्थस्य च महात्मनः संवादम् इममस्सौषम् अद्भुतं रोमहर्षणम् व्यासो प्रसादाच्च श्रुतवान् एतद्गुह्यमहं परम् योगं योगेश्वरात् कृष्णात् साक्षात् कथयत स्वयं। राजन् संस्मृत संवादम् इममद्भुतं केशवार्जुनयो पुण्यं इष्यामि च मुहुर्मुहुः। तच्च संस्मृत रूपमत्यद्भुतं हरे विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः। यत्र योगेश्वर कृष्ण यत्र पार्थो धनुर्धर तत्र श्री विजयो भूति ध्रुवानिति मतिर्मम। इति श्री महाभारते शतशास्त्रं संहितायां वैयासिकं भीष्म पर्वणि श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे मोक्षयोगो नाम अष्टादशोऽध्याय। ओम यदक्षरं परिभ्रष्टं मात्राहीनं च यद्भवेत् पूर्णं भवतु तत्सर्वं तत्प्रसादात् सुरेश्वरः। ओम तत्सत् ओम तत्सत् ओम तत्सत्।